ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र अत्सन्धिप्रकरणे भवामः। अस्य प्रकरणस्य पञ्चविंशः पाठः गतपाठः प्रवृत्तः। तस्मिन् पाठे अस्माभिः तत्र वान्तोयि प्रत्यये इति सूत्रे अपि च गोर्यूतौ छन्दस्युपसङ्ख्यानम् इति च सूत्रे तत्र वकारप्रश्लेषविषयः यः उक्तः तद्विषये चर्चा कृता। तत्र वकारप्रश्लेषः भाष्यसम्मतः भवति वा न वा इत्यत्र विदुषां के विचाराः तत्र भवन्ति इति केचन पक्षाः अस्माभिः तत्र उपस्थापिताः। अपि च सर्वान्ते वस्तुतः इदमेव अस्माभिः साधितं यत् अत्र वकारप्रश्लेषः वस्तुतः विद्वत्सम्मतः भाष्यसम्मतश्च वर्तते एव। अतः तत्र अस्माभिः दृष्टं यत् गव्यूतिः इत्यादिषु इति प्रयोगे गव् यूतिः इत्यवस्थायां यद्यपि गव इत्येतस्य तत्र निश्चयेन पदसंज्ञा भवत्येव, परन्तु सत्यामपि पदसंज्ञायां तत्र लोपशाकल्यस्य इत्यनेन सूत्रेण वकारस्य लोपः न भवति। सः अयं वकारस्य लोपः कुतः न भवति इति चेत् तत्र छन्दस्युपसङ्ख्यानं वान्तोयि प्रत्ययतः पूर्वम् अतिरिक्तः एकः वकारः तत्र प्रश्लिष्यते। तत्र च प्रश्लिष्टः सः वकारः एतं नियमं करोति यत् अत्र गोशब्दस्य स्थाने गव्यूति इति प्रयोगे गो इत्यस्य ओकारस्य स्थाने यः अवादेशः क्रियते सः अवादेशः तत्र निश्चयेन भवत्येव, तस्य श्रवणं भवत्येव, तस्य लोपः लोपशाकल्यस्य इत्यादिना न भवति। अतः प्रश्लेषस्य फलम् इदं तत्र भवति। एते विषयाः अस्माभिः गतपाठे पठिताः। तदनन्तरं वान्तो यि प्रत्यये इति एतस्य सूत्रस्य तत्र नियामकं सूत्रं पठितं पठ्यमानं च वर्तते। तच्च धातोस्तन्निमित्तस्य एव इति। तत्र सूत्रस्य अर्थः अस्माभिः दृष्टः। नाम यकारादौ प्रत्यये परे धातोः एचः चेत् वान्तादेशः तर्हि तन्निमित्तस्य एव इति। नाम धातोः यदि कश्चन एचवर्णः लब्धः क्वचित् ओकारः औकारो वा तर्हि तस्मिन् तस्य अवादेशः यदि कर्तव्यः तर्हि तादृशस्य एव अवादेशः एचः कर्तव्यः। नाम तादृशस्य एचः अवादेशः कर्तव्यः धातोः। नाम धातोः सः एच् भवति यदा सः एच् ततः परतः विद्यमानं प्रत्ययं निमित्तीकृत्य उत्पन्नः भवति। अस्माभिः तत्र उदाहरणद्वयं दृष्टं, लव्यम् अवश्यलाव्यम् इति। तत्र लव्यम् इत्यत्र ओकारः यः आगतः लू इति धातुः भवति, तस्य ऊ स्थाने ओ जातः। तत्र कारणं भवति परतः विद्यमानः आर्धधातुकसंज्ञकः प्रत्ययः यत् इति। अतः तत्र लव्यम् इत्यत्र यत् सत्यम् अचो यत् इत्यनेन यत् इत्येव भवति। अतः तत्र अवादेशः भवति। अवश्यलाव्यम् इत्यत्रापि परतः विद्यमानं ण्यतं निमित्तीकृत्य वृद्धिः जाता इति कृत्वा तस्य स्थाने आवादेशः सम्पन्नः। अन्यथा अयम् आवादेशः न भवितुमर्हति स्म। यदि ण्यतं निमित्तीकृत्य एषः औ अर्थात् एच् यदि उत्पन्नः न भविष्यत् तर्हि। ततः परम् अस्माभिः तत्र प्रत्युदाहरणचर्चा आरब्धा। नाम
तन्निमित्तस्य एव इति कुतः उच्यते? तर्हि तत्र अस्माभिः दृष्टं, नाम यत्र एषः ओ वर्णः अथवा एषः औ इति वर्णः परतः विद्यमानं प्रत्ययम् आदाय अथवा प्रत्ययं निमित्तीकृत्य उत्पन्नः न भवति, तत्र तु प्रत्यये परतः अपि, नाम यकारादौ प्रत्यये परतः अपि अस्य स्थाने तत्र अवादेशः अथवा आवादेशः अर्थात् वान्तादेशः न भवति। तदर्थम् अस्माभिः एकम् उदाहरणं दृष्टं प्रथमं। तच्च उदाहरणं कथम् इति चेत् वेयतन्तुसन्ताने आङ् उपसर्गपूर्वकस्य वेयतन्तुसन्ताने इति धातोः तत्र लट्लकारे कर्मलट्लकारे नाम कर्मणि प्रयोगे लट्लकारे प्रथमपुरुषस्य एकवचने ओयते इति रूपम् अस्माभिः साधितं। तत्र अस्माभिः दृष्टं यत् तत्र यः उत्पन्नः वर्तते ओकारः, यः लब्धः वर्तते ओकारः, सः ओ इति वर्णः अथवा तस्य ओ इत्यस्य निष्पादने तत्र परतः विद्यमानः यः यकारादिः प्रत्ययः वर्तते यक्, सः कारणं न भवति। एवं खलु? प्रत्यक्षतया कारणं न भवति, सः सम्प्रसारणाय कारणं भवति, परन्तु अत्र आदगुणः इत्यस्य प्रवृत्त्यर्थम् अथवा ऊस्थाने तत्र ओ इति भवेत् इति एतदर्थं सः यकारादिः प्रत्ययः कारणं न भवति। तत्र अस्माभिः दृष्टं ऊयते इति यत् क्रियापदं सिद्ध्यति ततः आङ् उपसर्गः यः योजितः भवति तस्य ऊयते इत्यस्य च ऊ इति वर्णस्य तत्र मेलनेन योजनेन ओ इति वर्णः सिद्धः भवति। समीचीनम्। अतः अयम् अत्र लब्धः यः ओकारः सः तन्निमित्तः नास्ति, नाम परतः विद्यमानं यकारादिप्रत्ययं निमित्तीकृत्य नोत्पन्नः वर्तते। अतः अस्य ओ इत्यस्य स्थाने वान्तो यि प्रत्यये इत्यनेन तत्र अवादेशः अपि न भवति इति। समीचीनं। तदनन्तरं तत्र अग्रे कश्चन विचारः आरब्धः, नाम तत्र उदाहरणद्वयं दत्तम् अस्ति मूले। किमर्थम् एकेनैव उदाहरणेन सन्तुष्टिः न जाता वा? तन्निमित्तस्य एव इति पदस्य चारितार्थं खलु वक्तव्यम्। एकम् उदाहरणं पर्याप्तं भवति स्म, कुतः द्वितीयमपि उदाहरणं तत्र दत्तम् इति चेत् सत्यं, परन्तु प्रथमे उदाहरणे काचित् अरुचिः अथवा अस्वारस्यम् इव प्रतीयते ग्रन्थकारस्य। अतः यत् सटीकम् उदाहरणमस्ति तत् अग्रे दत्तम्। अस्तु, प्रथमे उदाहरणे का अरुचिः अथवा किम् अस्वारस्यम् अनुभूयते इति चेत् तत्र अस्माभिः पठितं यत् तत्र न धातुलोप आर्धधातुके इति सूत्रे भाष्ये आदगुणः इत्यनेन यः गुणः क्रियते तस्य गुणस्य ओकारस्य, नाम ओरूपः गुणः खलु क्रियते, पदद्वयापेक्षत्वं भवति। नाम पदद्वयस्य पदस्य अपेक्षां करोति इति। अतः तस्य बहिरङ्गत्वं भवति। कदा? वान्तादेशे कर्तव्ये तस्य बहिरङ्गत्वं भवति। अतः वान्तादेशे कर्तव्ये तस्य बहिरङ्गतया असिद्धत्वं भवति, नाम सिद्धत्वं तस्य नास्ति। कस्य दृष्टौ? वान्तादेशस्य दृष्टौ। वान्तादेशः कः? वान्तो यि प्रत्यये इति। तर्हि वान्तादेशस्य दृष्टौ यदि तस्य असिद्धत्वं सम्पद्यते तर्हि तस्य दृष्टौ तत्र ओकारः एव नास्ति, नाम गुणः एव नास्ति। गुणः एव नास्ति तर्हि तत्र स्वतः एव अवादेशः न प्राप्नोति। तर्हि एतद् उदाहरणार्थं तन्निमित्तस्य एव इति ग्रहणं सूत्रे कर्तव्यम् इति यदुच्यते तथा नास्ति। तत्तु प्रकारान्तरेणापि निवृत्तः भवति। कः? अवादेशः प्रकृते। कथं प्रवृत्तः भवति? असिद्धं बहिरङ्गमन्तरङ्गे इति अधुना पठितमेव अस्माभिः। समीचीनम्।
एवं तर्हि अत्र यद् उदाहरणं सङ्गतं भवति तदुदाहरणमत्र दत्तं किम् औयत। तर्हि अत्र एवं तु न चिन्तनीयम् औयत इत्येव सङ्गतम् उदाहरणं। किमर्थं तर्हि ओयते इति उदाहरणं दत्तम् इति चेत् सत्यम् औयत इत्येव लङ्लकारस्य उदाहरणमेव सङ्गतं, तथापि लटः उदाहरणे अत्र प्रयोजनं किं? बहूनि प्रयोजनानि सन्ति। एकं तु असिद्धं बहिरङ्गमन्तरङ्गे यदि या पठिता अस्ति व्यवस्था परिभाषाप्रकरणे, तस्याः किञ्चित् पुनः स्मारणं भवति, प्रवेशः भवति तस्यां, नाम तस्याः परिभाषायाः इतोपि उदाहरणान्तरं ज्ञातं भवति। किञ्च अग्रे तां परिभाषामादाय ये विचाराः कर्तव्याः सन्ति ते विचाराः दार्ढ्यं प्राप्नुवन्ति, तेभ्यः विचारेभ्यः तत्र पृष्ठभूमिः अस्माकं दार्ढ्यं प्राप्नोति, एवं खलु। किञ्च चिन्तनाय एकः अवसरः लभ्यते। अत्र तन्निमित्तस्य एव इति पदस्य चारितार्थ्यम् अस्ति वा न वा इति। तर्हि अस्माभिः अत्र आलोडितं चारितार्थ्यं नास्ति। किञ्च एतेन सह शास्त्रे अग्रे विचारयिष्यमाणानां पूर्वोत्तरपक्षाणां तत्र आत्मसात्करणं कर्तुम् अथवा आत्मसात्करणार्थम् अपि अस्माकं सामर्थ्यं निर्मितं भवतु। एवं तर्हि तद् अग्रिमम् उदाहरणम् अस्माभिः इदानीं साधनीयं वर्तते। तस्मिन् उदाहरणे च अस्माभिः तन्निमित्तस्य एव इति यद् ग्रहणं कृतं वर्तते सूत्रे, तस्य चारितार्थ्यम् अस्माभिः प्रतिपादनीयम् अस्ति। एतावान् विषयः अस्माभिः गतपाठे पठितः पञ्चविंशे पाठे। तदधुना षड्विंशः पाठः भवत्यारब्धः। अस्मिन् षड्विंशे पाठे वयं तत्र आदौ तु औयत इत्यस्य प्रयोगस्य रूपसिद्धिं कुर्मः। तदनन्तरं तन्निमित्तस्य एव इत्यस्य अत्र कथं चारितार्थ्यं भवति पूर्णतया इति अपि वयं सविस्तरं ज्ञास्यामः। तदर्थं व्याख्या अनुसर्तव्या। किं कथयति पश्यन्तु। औयतेति वेयः केवलात् कर्मणि लङ्। समीचीनं। नाम अत्र कर्मणि एव लङ्लकारः वर्तते। अत्र केवलात् इति किमर्थं कथयति? नाम अत्र आङ् उपसर्गः नास्ति। नाम यथा लट्लकारे भवद्भिः तत्र अथवा अस्माभिः तत्र आङ् इत्युपसर्गमादाय चिन्तनं कृतं, तद्वत् अत्र आङ् इति न भवति, परन्तु एषः केवलः धातुः वर्तते। नाम उपसर्गसहितः धातुः अत्र नास्ति। क्व औयत इत्यत्र अत्र एष नाम अयं प्रयोगः केवलस्य शुद्धस्य वेय इति धातोः वर्तते। तेन सह उपसर्गः तत्र न योजितः वर्तते। अतः कथितवान् वेयः केवलात् कर्मणि लङ् इति। समीचीनं। ततः आत्मनेपदादिपूर्ववत्, नाम तदेव लङ् लङः त प्रत्ययः, आत्मनेपदसंज्ञकः त प्रत्ययः, तत्र यगाग मध्ये यक् प्रत्ययः, अतः वे य त इति स्थितिः भवति। समीचीनं। लङ्लकारे वयं प्रायशः शृणुमः अ इति आरम्भे श्रूयते अथवा आ इति आरम्भे श्रूयते। ये तु धातवः हलादयः भवन्ति भू इत्यादयः, तेषां तु लङ्लकारे आरम्भे अ इति श्रूयते। अतः अभवत् इति क्रियापदं भवति। ये च धातवः अजादयः भवन्ति तेषाम् आरम्भे आ इति श्रूयते। कदाचित् परतः विद्यमानेन वर्णेन सह मिलित्वा तेषां वृद्धिः भवति। न यद्यपि वृद्धिरेव भवति, अतः वृद्धिवर्णात् परं तत्र भिन्नमेव किञ्चित् रूपं श्रूयते, अ इति न श्रूयते। परन्तु एषा व्यवस्था अजादीनां धातूनां कृते एव वर्तते। ते च अजादयः धातवः, तेषां च विशिष्टा व्यवस्था विस्तरेण तत्र तिङन्ताधिकारे अस्माभिः ज्ञास्यते। सद्यस्तु कथयति अग्रे आडजादीनाम् इत्याट्। तदेव इदं सूत्रमग्रे पठिष्यते। एतेन सूत्रेण आडागमः भवति। कुतः? पूर्वमादौ सम्प्रसारणं खलु कर्तव्यं। नाम वयं कस्यां स्थितौ स्मः? वयं स्मः वे य त। समीचीनं। धातोः सम्प्रसारणं
केन वचि स्वपि यजादीनाङ्किति इति सूत्रं पठितमासीत् खलु तेन वकारस्य उ इति सम्प्रसारणम् उ ए यत सम्प्रसारणाच्च इत्यनेन पूर्वरूपं नाम उ ए अनयोः स्थाने उ इत्येव भवति तस्य दीर्घश्च भवति दीर्घः पूर्वं कृतः आसीत् तद्वद् अत्रापि अकृतसार्वधातुकयोर्दीर्घः इति अतः तत्र ऊयते अत्र तेन भवति त एव भवति यतः टित आत्मनेपदानान्टेरे इति एषा व्यवस्था टितामेव नाम टिल्लकाराणामेव ङिल्लकाराणां न लट् लुट् लोट् इत्यादिषु एव न तु लङ् लुङ् लिङ् इत्यादिषु इत्यर्थः समीचीनम् अतः किं जायते तर्हि ऊयत इत्यवस्थायां लङ्लकारे तत्र आडजादीनाम् इत्यनेन आडागमः भवति कुतः सम्प्रसारणानन्तरम् इदानीम् अस्य धातोः तत्र अजादित्वं सम्पन्नं वर्तते पूर्वं तु हलादित्वमेव आसीत् परन्तु सम्प्रसारणात् परम् अधुना अजादित्वम् अस्य धातोः वर्तते अतः आट् इति आगमः भवति स च टित्वात् आद्यवयवः भवति कस्य धातोः च भवति आगमश्च यस्य भवति तस्य एव अवयवत्वेन आगत्य तिष्ठति इति अस्माभिः पूर्वम् आद्यन्तौ टकितौ इत्यत्र पठितमेव वर्तते अतः अत्र आडागमः भवति आटः आ इति अवशिष्यते समीचीनम् अतः आ ऊयत तदनन्तरं किं कथयन्नस्ति ग्रन्थकारः तत् पश्यन्तु आटश्च इति वृद्धिः औकारः तत्र आटः एचि परे पूर्वपरयोः वृद्धिरेकादेशः भवति इति अस्माभिः पठिष्यते आटश्च इति सूत्रपठनवेलायाम् अतः तेन अत्र आ ऊयते इत्यत्र यद्यपि गुणः प्राप्तः भवति आदुगुणः इत्यनेन तथापि अत्र यथा गतसूत्रे गत उदाहरणे तत्र आङः आ अपि च परतः ऊयते इत्यस्य ऊ आसीत् तथापि तत्र वृद्धिः न जाता कुतः यतः तत्र आट् नास्ति तत्र आङ् अस्ति यत्र तु आट् भवति तत्र आटश्च इत्यनेन वृद्धिः जायते समीचीनम् अतः वृद्धौ सत्यां किं भवति तत्र औ इति भवति समीचीनम् औ ततश्च यत मेलनेन औयत इति रूपं सिद्धं भवति समीचीनम् अग्रे कथयति तस्य परादिवद्भावेन धात्ववयवत्वेपि तदेव अन्तादिवच्च इति परादिवद्भावः यथा गत उदाहरणे अस्माभिः चर्चितः नाम धातोः एव सर्वात्मना एषः यः एकादेशः जातः सः धातोः एव अङ्गभूतः अथवा धातुरेव इति यदि कर्तव्यः अथवा धातोः तस्य धातोः अवयवत्वेन यदि सम्पादनीयः सः एकादेशः यतः योऽयम् एकादेशः जातः वर्तते सः एकादेशः पूर्णरूपेण धातुत्वमपि न भजते आट्त्वमपि न भजते आम् आट् धातोः एव अङ्गभूतः इति अङ्गीक्रियते परन्तु तथापि अत्र परादिवद्भावः प्राप्तः भवति नाम अन्तादिवच्च इत्यनेन तच्च विस्तरेण अग्रे पठिष्यति इति उक्तमेव अस्याः अपि पङ्क्तेः इतोपि सूक्ष्मतया तत्र समन्वयनाय यदि अस्माकम् इच्छा अस्ति तर्हि वयम् आटश्च इति क्षन्तव्यः अन्तादिवच्च इति सूत्रं पठित्वा पुनः अत्र एकवारं यदि दृष्टिं कुर्मः तदा विषयः स्पष्टः इतोपि स्यात् इति सद्यस्तु अत्र भवन्तः एवं चिन्तयन्तु यः एकादेशः जातः खलु सः तत्र धातोः एव अवयवभूतः भवति इति कृत्वा परादिवद्भावः अत्र आश्रीयते अतः किं कथयति तस्य नाम तस्य कस्य औकार इति औ इति वृद्धिरेकादेशः यः जातः आ उ अनयोः स्थाने यतः गुणं प्रबाध्य अत्र वृद्धिरेकादेशः प्रवृत्तः इति उक्तमेव अतः तस्य परादिवद्भावेन धात्ववयवत्वेपि नाम धातोः अवयवत्वे अपि नाम धातोः अवयवरूपः सः इति कृत्वा तथापि यादिप्रत्ययनिमित्तकत्व अभावात् एवं खलु
सः धातोः अवयवरूपः अस्ति, सत्यं तथैव अस्ति। यथा लाव्यम् इत्यत्र अश्वलौ इति धातोः अवयवरूपः औ इति सिद्धः, तद्वत् अत्रापि अयं धातोः एव अवयवरूपः वर्तते औकारः। तथापि परतः विद्यमानः यः यकारादिः प्रत्ययः वर्तते, यक् मध्ये य इति रूपेण यः श्रूयमाणः वर्तते, सः तत्र अस्य औत्वसम्पादने निमित्तं न भवति। एवं खलु? कुतः? यतः अयं तु आटश्च इत्यनेन उत्पादितः कः औ इति, तस्य च कृते परतः ए च अपेक्षितः, अपि च पूर्वं विद्यमानः आट् कश्चन अपेक्षितः। नैव, परतः अच् अपेक्षितः, पुरतः आट् अपेक्षितः, स च अत्र लब्धः एव। एच् तु नास्ति, अच् एव अस्ति। कुतः? यतः सम्प्रसारणादिकं कृत्वा उ इति लभ्यते परतः। समीचीनम्। अतः गुणं प्रबाध्य अत्र वृद्धिः प्रवृत्ता। समीचीनम्। एवं तर्हि एषः औ इति आगतः तत्र कारणीभूतौ अर्थात् निमित्तद्वयं भवति। कारणीभूतौ द्वौ वर्णौ भवतः अथवा निमित्तद्वयं भवति, आ अपि च उ। एषः यकारादिः प्रत्ययः य इति न भवति, साक्षान्निमित्तं न भवति। तदङ्गीकुर्मः यद् वकारस्य सम्प्रसारणत्वेन ऊ निर्माणाय तस्य निमित्तत्वं वर्तते। यतः सः वचसुपि यजादिनाङ् इति इत्येतस्य कृते अपेक्षितः, परन्तु वृद्ध्यर्थं नापेक्षितः। औ इति वर्णस्य यत् स्वरूपम् अस्माकं सविधे लभ्यते वृद्धिविधानं कृत्वा, तद्वृद्धिविधानार्थं यकः योगदानं नास्ति, साक्षात् योगदानं नास्ति। अतः तत्र यकारादिप्रत्ययं निमित्तीकृत्य अयम् औकारः नास्ति, नाम तन्निमित्तस्य एव अयं नास्ति। कः? औकारः यः उत्पन्नः वर्तते, नाम कं यकारादिप्रत्ययं निमित्तीकृत्य नोत्पन्नः वर्तते एषः औ इति वर्णः। अतः अस्य आवादेशोऽपि न भवति इति। एवं खलु? अतः औयत इत्येव तत्र प्रयोगः भवति इति। अत्र एतदर्थं तत्र तन्निमित्तस्य एव इति रूपम् अपेक्षितम्। समीचीनम्। अग्रे कथयति नात्र वृद्धेः बहिरङ्गत्वम् इति। नाम यथा गतसूत्रे आदुगुणः इति इत्यनेन उच्यते, नाम तस्य पदद्वयापेक्षा वर्तते, अतः तस्य बहिरङ्गत्वं वर्तते। अत्र तु वृद्धेः बहिरङ्गत्वं नास्ति, तथा अत्र बहिरङ्गत्वं नास्ति। कुतः? पदद्वयापेक्षाभावात्, पदद्वयापेक्षत्वाभावात् इति। नाम अत्र वृद्धेः कृते पदद्वयं नापेक्षितमस्ति अत्र। कुतः? यतः अत्र द्वयोः पदयोः मध्ये वृद्धिः न क्रियमाणा वर्तते। कुतः? यतः प्रकृते कयोः मध्ये वृद्धिः उच्यमाना वर्तते? आ उ। ऊ कः वर्तते? नाम धातुः एव, धातोः एव सम्प्रसारणादिकं कृत्वा तत्र ऊ इति लब्धः वर्तते खलु। तस्मात् पूर्वं यथा गत उदाहरणे आङ् इति पृथक् पदम् आसीत्, तस्य पदत्वम् अस्ति, परन्तु सः तेषाम् अर्हता भवति यत् ते क्रियापदैः सह पूर्वं युक्ताः भवन्ति, ते प्राग्धातोः इति अस्ति नियमः, पठिष्यते अग्रे। ते के गत्युपसर्गसंज्ञाः धातोः प्राक् प्रयुज्यन्ते इति। पदत्वं तु तेषाम् अस्ति एव, तच्च अस्माभिः संज्ञाप्रकरणे पठितं, कथं तेषां पदत्वं भवति इति। भवतु। एवञ्च प्रकृते यः आट् विहितः सः तु धातोः खलु विहितः, किञ्च आगमरूपः सः वर्तते वा न वा? तस्य एव अवयवरूपश्च वर्तते, तस्मात् पृथक् नास्ति। अस्माकं शरीरे अस्माकम् अङ्गुलिः वर्तते, किं तस्याः पृथक्तया अस्तित्वं भवति वा? न खलु। अस्माकं शरीरावयवत्वेन शरीरे एव परिगणनं तस्यापि। एवञ्च धातोः अवयवत्वेन तत्र काचित् प्रसिद्धः परिभाषा अपि अस्ति, यदागमास्तद्गुणीभूतास्तद्ग्रहणेन गृह्यन्ते इति तस्याः अभिप्रायः। नाम ये आगमाः भवन्ति ते आगमाः यस्य विहिताः वर्तन्ते तन्नामना एव तेषां ग्रहणं भवति इति अर्थः। नाम तेभ्यः पृथक् न भवन्ति ते इत्यर्थः। तदपि अग्रे पठिष्यते, परन्तु तस्याः परिभाषायाः स्वारस्यम् अथवा अर्थभूतः सिद्धान्तस्तु अस्माभिः पूर्वम् आद्यन्तौ टकितौ इत्यादि परिभाषापठनवेलायां पठितः एव, ज्ञातः एव वर्तते।
समीचीनम्। एवञ्च प्रकृतिवृद्धेः बहिरङ्गत्वं नास्ति। कुतः? पदद्वयापेक्षत्वाभावात्। अत्र द्वयोः पदयोः मध्ये वृद्धिर्न जाता वर्तते भोः इति। प्रकृते तु ययोः मध्ये वृद्धिः जाता वर्तते तौ एकस्य एव पदस्य अङ्गभूतौ अथवा तत् एकमेव पदं। कुतः? यतः धातोः एव अवयवरूपः सः आ इति। यः आट् वर्तते, टित्वात् यः आद्यवयवः वर्तते आद्यन्तौ ठकितौ इति एतत् परिभाषाबलात् इति। एवं किल? अतः प्रकृते इत्येवं रीत्या तत्र कर्तव्यं भवति समन्वयनम्। अतः बहिरङ्गत्वात् तत्र वृद्धिरेव न प्राप्ता। विषयस्तु एषः वर्तते। बहिरङ्गत्वात् तत्र यथा गतसूत्रे गुणस्य अन्तरङ्गत्वात् गुणः एव नास्ति वान्तो इ प्रत्यये इति अन्तरङ्गस्य शास्त्रस्य दृष्टौ। तद्वत् अत्रापि वृद्धेः बहिरङ्गत्वात् वृद्धिः सिद्धैव नास्ति अन्तरङ्गस्य वान्तादेशस्य दृष्टौ इति तु न शङ्कनीयं। कुतः? यतः अत्र द्वयोः पदयोः मध्ये वृद्धिर्न जाता वर्तते यतः गतोदाहरणे। समीचीनम्। अतः प्रकृते वान्तो इ प्रत्यये इत्यनेन वान्तादेशः प्राप्यते एव, परन्तु सः न भवतु इति एतदर्थं धातोः चेत् वान्तादेशः तर्हि तन्निमित्तस्य एव इति नियमः तन्निमित्तस्य एव इति ग्रहणेन क्रियते इत्यर्थः। समीचीनम् इति कश्चन विचारः एतावता समाप्तः वर्तते। नाम धातोस्तन्निमित्तस्य एव इति सूत्रस्य आरम्भस्य प्रयोजनं किम् इति एतस्य विषये वयम् अत्र ज्ञातवन्तः स्मः एतावता। समीचीनम्। इदानीम् अग्रे केचन ऊर्ध्वस्तरीयाः विचाराः क्रियन्ते, परन्तु एतावता यदि भवद्भिः सम्यक् श्रुतं, सम्यक् अवधारणं कृतं, तर्हि अग्रिमे विचाराः अपि निश्चयेन अवगताः भविष्यन्ति। तथापि इतः अग्रे यदि क्वचित् यत्नेनपि सद्यः यत्नेनापि यदि नावगम्यमानं वर्तते तर्हि तत्र चिन्तायाः विषयः नास्ति। कालानन्तरम् अग्रे स्वतः एव अयं विषयः स्फुटः भविष्यति। तथापि उच्यते। कथयति। किं कथयति? सिद्धे सत्यारम्भो नियमार्थः इति पूर्वम् अस्माभिः पठितं खलु। नाम नियमस्य किं लक्षणम्, इदञ्च नियमसूत्रं वर्तते इति अस्माभिः उक्तमेव। नाम सिद्धे सत्यारभ्यमाणो विधिः नियमाय भवति इति न्यायेन नियमविधिः सिद्धेः तन्निमित्तस्य एव इति एवकारस्तु विपरीतनियमव्यावृत्त्यर्थः इति। अस्याः पङ्क्तेः सामान्येन मया पठनं कृतम्। इदानीम् अस्यां पङ्क्तौ पूर्वपक्षं वदामि। उत्तरपक्षः अपि अस्यामेव पङ्क्तौ वर्तते, परन्तु उत्तरपक्षस्य स्पष्टता अग्रिमेण विवरणेन भविष्यति प्राप्ता। सद्यस्तु अस्याः पङ्क्तेः अपेक्षा का? किमर्थम् एषा पङ्क्तिः आरब्धा वर्तते तदुच्यते। इदानीम् इतः आरभ्य सूत्रे एतावत्पर्यन्तं तु अस्माभिः तन्निमित्तस्यैव इति पदस्य ग्रहणं, नाम तन्निमित्तस्य एव इति अनयोः द्वयोः पदयोः ग्रहणं कुतः इति सामान्येन चर्चा कृता, अथवा अस्य सूत्रस्य प्रयोजनं किम् इति सामान्येन चर्चा कृता। उदाहरणानि प्रदत्तानि। औय्यत इत्यत्र तु पूर्णतया अस्माभिः तत्र नाम सूत्रप्रयोजनं दृष्टमेव। समीचीनम्। अधुना अत्र किं नाम सूत्रे एव इति किमर्थम्? सूत्रं धातोस्तन्निमित्तस्य एतावदेव भवतु। एतावदेव सूत्रं यदि कृतं तर्हि सिद्धे सति आरभ्यमाणः विधिनियमाय भवति। नियमसूत्रमिदं सिद्धं भविष्यत्येव खलु। एवं खलु। वान्तो इ प्रत्यये इत्यनेनैव सिध्ये नाम लाव्यम् अवश्यलाव्यम् इत्यादिषु तेनैव वान्तादेशः सिद्ध्यति इति कृत्वा, तथापि धातोस्तन्निमित्तस्य इत्येव सूत्रं क्रियते, एव ग्रहणं न क्रियते यदि, तर्हि किं स्यात्? तर्हि अपि अपेक्षितं सर्वं सिद्ध्येत खलु। कुतः? न्यायः अस्ति खलु एकः। सिद्धे सति आरभ्यमाणः विधिः नियमाय भवति। नाम गतसूत्रेणैव सिद्धं यदि, तर्हि अत्र पुनरपि अयं विधिः यः आरब्धः तेन
नियमः स्वयमेव सिद्धः भवति खलु यत् धातोश्चेत् वान्तादेशस्तर्हि तन्निमित्तस्य एव इति। अतः एव ग्रहणं कुतः कर्तव्यं तदेव अत्र उच्यते। नाम एव ग्रहणमपि अपेक्षितं, तस्य भिन्नं प्रयोजनं किमपि वर्तते। यद्यपि सत्यं धातोस्तन्निमित्तस्य इति एतावता एव तत्र सूत्रेण अपेक्षितार्थलाभः भवति अङ्गीकुर्मः। सिद्धे सति आरभ्यमाणः विधिनियमाय भवति इति नियमे इति न्यायद्वारा। परन्तु अत्र एवकारस्य किमपि प्रयोजनम् अन्यदपि अस्ति, तद् ज्ञातव्यम् अस्माभिः। किम् अस्ति तद् वदन् अस्ति। पुनः पङ्क्तिं पश्यन्तु। पक्षः कः अत्र विचार्यमाणः वर्तते, तस्य विचारस्य कश्चन प्रवेशः बुद्धौ भविष्यति। किं कथयति पश्यन्तु। सिद्धे सत्यारम्भो नियमार्थः, अर्थात् सिद्धे सत्यारभ्यमाणः विधि नियमार्थः भवति इति यदस्माभिः पठितं पूर्वं, तदेव वचनमिदं किञ्चित् लाघवेन उक्तं तावदेव। इति न्यायेन नियमविधिसिद्धेः, स्वतः एव अयं नियमविधिः सिद्धः भवति। तन्निमित्तस्य एव नाम इत्यस्मिन् पदे अग्रे कथयति इत्येवकारस्तु, नाम तन्निमित्तस्य एव इति एवकारस्तु, नाम इत्यत्र एवकारः यः वर्तते सः तु विपरीतनियमव्यावृत्त्यर्थः इति। कश्चन विपरीतनियमः यदि सम्प्राप्तः भवति तर्हि तस्य विपरीतनियमस्य व्यावृत्त्यर्थम् अत्र एवकारः पठ्यते इत्यर्थः। तर्हि कोऽसौ विपरीतनियमः, आदौ तु तज्ज्ञातव्यं, क्व च तस्य प्राप्तिः भवति, कथञ्च प्राप्तिः भवति इति सर्वं ज्ञातव्यं। तदनन्तरं तस्य व्यावृत्त्यर्थं, नाम तस्य व्यावृत्तिः किमर्थम् अपेक्षिता इत्यपि ज्ञातव्यं। तर्हि कथं तस्य व्यावृत्तिः अत्र एवकारेण भवति इत्यपि अस्माभिः अग्रे स्पष्टता कर्तव्या वर्तते। समीचीनम्। अतः अग्रे द्वित्राभिः पङ्क्तिभिः यः विचारः अत्र वक्तुम् इष्यमाणः, तत्र इष्यमाणः वर्तते ग्रन्थकारेण, तस्य विचारस्य अस्यां पङ्क्तौ तत्र नाम एषा पङ्क्तिः अवतरणिकारूपेण उपस्थापिता व्याख्यात्र। एवं खलु। तर्हि विपरीतनियमव्यावृत्त्यर्थः इति उक्तः खलु। कः सः एवकारः इति। तर्हि सः कुतः इति चेत् तद् अग्रे उच्यते। एवकाराभावे हि, नाम यदि एवकारः अत्र न क्रियेत तर्हि यादिप्रत्ययनिमित्तकस्य चेत् वान्तादेशः, एवं खलु। यादिप्रत्ययनिमित्तकस्य चेत् वान्तादेशः, तर्हि धातोः एव एचः इत्यपि नियमः प्रतीयेत इति। धातोः यः एच् वर्तते तस्य एव तत्र वान्तादेशः स्यात् इत्यपि नियमः स्यात्। नाम एतावता एषः तु नियमः अस्माभिः दृष्टः एव। कः नाम तत्र धातोश्चेत् वान्तादेशः, तर्हि तं यकारादिप्रत्ययं निमित्तीकृत्य यः एच् उत्पन्नः वर्तते धातौ, अर्थात् एकारः ओकारः अथवा औकारः यः उत्पन्नः वर्तते, तस्य एव तत्र वान्तादेशः भवति इति तु नियमः स्यात्। परन्तु अन्यः अपि नियमः स्यात्। कः नाम धातोः यः वर्तते एच् तस्य एव तत्र वान्तादेशः स्यात्। सः नियमः वस्तुतः नापेक्षितः। नाम धातोः एव एच्, तस्य धातोः एव स्थाने अवादेशः भवतु इति नियमः स्यात्। अयं नियमः नापेक्षितः। कुतः? यतः यत्र धातोः नास्ति एषः ओकारः, एवं खलु। परतः विद्यमानं यकारादिप्रत्ययं निमित्तीकृत्य तु लब्धः वर्तते एषः ओकारः, परन्तु धातोः नास्ति यदि, परन्तु एषः ओकारः यदि धातोः नास्ति तर्हि तत्र तु अवादेशः न स्यादेव। कस्यचित् शब्दरूपस्य यदि सः ओकारः वर्तते, तस्मात् यकारादिप्रत्ययः अपि परतः वर्तते, तर्हि तु तत्र अवादेशः एव न स्यात्।
अपि च अवधानेन पश्यन्तु वान्तो यि प्रत्यये इत्यनेन सूत्रेण यकारादौ प्रत्यये ओदौ तोः अव आव एतौ स्तः इत्येव उच्यते। गव्यं नाव्यम् इत्यादीनि रूपाणि साध्यन्ते खलु। एवमेव तत्र यदि अत्र एवकारः न स्यात् तर्हि अन्यः अपरः नियमः कः प्रसूतः स्यात्, यत् धातोः एव यः ओ अथवा औ तस्य स्थाने एव अव अथवा आव इति स्यात्। ततः भिन्नस्य नाम प्रातिपदिकस्य कश्चन यदि ओकारः अथवा औकारः वर्तते तस्य वान्तादेशः न स्यात् इति एतादृशः विपरीतनियमः अपि प्रसूतः स्यात् यदि एवकारः नात्र पठ्येत। यदि तु एवकारः पठ्येत तर्हि धातोः तन्निमित्तस्यापि वान्तादेशः भविष्यति। अपि च यः प्रातिपदिकस्य कस्यचित् अथवा शब्दरूपस्य कस्यचित् ओकारः औकारो वा वर्तते, क्वचित् लब्धः वर्तते यदि प्रक्रियायां, तर्हि तस्यापि तत्र वान्तादेशः भवतु, एतदर्थं तत्र एवकारः भवति इति। समीचीनं। पश्यन्तु, पुनः पठन्तु पङ्क्तिम्। एवकाराभावे हि नाम एवकारस्य अभावे तु यादिप्रत्ययनिमित्तकस्य चेत् एचः वान्तादेशः नाम चेत् नाम यदि प्रत्ययनिमित्तकस्य वान्तादेशः यदि कर्तव्यः तर्हि धातोः एव एचः इति नियमः प्रतीयेत। एवं खलु। तथा च बाभ्रव्य इत्यत्र वान्तादेशः न स्यात् तर्हि दर्शयतु। इदानीं जिज्ञासा अस्माकं जायते खलु, नाम तादृशं स्थानं किं वर्तते, यत् स्थानं यस्मिन् स्थाने प्रातिपदिकस्य अपि ओकारस्य तत्र प्रत्ययनिमित्तीकृत्य नाम प्रातिपदिके विद्यमानः यः ओकारः वर्तते सः प्रत्ययनिमित्तीकृत्य तु उत्पन्नः भवति, परन्तु सः धातोः ओकारः न भवति, परन्तु प्रातिपदिकस्य ओकारः भवति। तादृशम् उदाहरणं किम् इति जिज्ञासायां तदुदाहरणं भवति बाभ्रव्यः इति। समीचीनम्। अतः तत्र बाभ्रव्य इत्यस्य रूपसिद्धिः द्रष्टव्या, तदा ज्ञायते, स्पष्टं भवति। उच्यते अग्रे, पश्यन्तु। बभ्रोः अपत्यं बाभ्रव्यः इति। बभ्रुः कश्चन, तस्य अपत्यं कः, बाभ्रव्यः। समीचीनं। तत्र कथयति मधुबभ्रोर्ब्राह्मणकौशिकयोः इति तद्धितेषु एकं सूत्रं पठिष्यते, तेन यञ् इति प्रत्ययः क्रियते अपत्यार्थे। समीचीनं। का स्थितिः जायते, बभ्रु यञ् बभ्रु य इत्यवस्थायाम् ओर्गुणः। समीचीनं। तेन किमुच्यते, ओः गुणः नाम ओः तत्र उकारः वर्तते खलु। तत्र उ इत्यस्य षष्ठीविभक्तिः वर्तते, तर्हि तत्र अर्थः कः भवति तस्य, उवर्णान्तस्य अङ्गस्य भस्य गुणः स्यात् तद्धिते परे। नाम तादृशस्य एव गुणः भवति यद् उवर्णान्तं भवति। समीचीनं। किञ्च तस्य भसंज्ञा अपि अपेक्षिता। समीचीनं। भसंज्ञा तदैव लप्स्यते यदा यकारादिप्रत्ययः परतः भविष्यति। अतः अस्य अत्र यः गुणः अत्र यः क्रियमाणः वर्तते तस्य गुणस्य उत्पादने परतः नाम गुणरूपिणः ओकारस्य उत्पादने परतः विद्यमानः यञ् प्रत्ययः कारणरूपः वर्तते। यतः तद्धितप्रत्ययः परतः अपेक्षितः, ततः परमेव ओर्गुणः इत्यस्य प्रवृत्तिः भवितुमर्हति इति ओर्गुणः कथयति। समीचीनम्। अतः यञ् इति ञञः अपि य इति अवशिष्यते। य इति तद्धितप्रत्यये परतः प्रकृते बभ्रु इत्यत्र यः उकारः वर्तते तस्य उकारस्य गुणः ओकारः भवति। समीचीनम्। अतः का स्थितिः जायते, बभ्रो य आदिवृद्धिः भवति। ञञ् इति ञित् अस्ति, अतः तद्धितेषु चामादेः इति एकं सूत्रम् अग्रे पठिष्यते। तेन आदिः यः अस्ति अत्र अच् बकारोत्तरवर्ति अकारः तस्य आ इति वृद्धिः भवति। का स्थितिः जायते, बाभ्रो य। समीचीनम्। इदानीं बाभ्रो य इत्यत्र यान्तादेशः क्षन्तव्यः, वान्तादेशः कर्तव्यः। केन कर्तव्यः,
इति चेत् वान्तो इ प्रत्यये इत्यनेनैव खलु कर्तव्यः। अतः वयं तस्य अवादेशं कुर्मः। बाभ्र अव य बाभ्रव्य सुसस्य ऋतुविसर्गे सति बाभ्रव्यः इति रूपं सिद्ध्यति। समीचीनम्। इदानीम् अत्र अस्माकं यः सिद्धान्तः प्रचलति तत्र कर्तव्यः अस्ति अस्माभिः, तत्र कर्तव्यं वर्तते अवधानं। किम्? एवकारः यदि न स्यात् तर्हि विपरीतः नियमः प्रसूतः स्यात्। विपरीतः नियमः कः? नाम तं यकारादिप्रत्ययं निमित्तीकृत्य यः ओकारः अथवा औकारः लभ्यते सः धातोः एव यदि, तर्हि एव तस्य वान्तादेशः भवति। तर्हि प्रकृते तु यकारादि नाम परतः ञै इति अपत्यार्थकं ञै इति प्रत्ययं निमित्तीकृत्य धातोः यः वर्तते ओकारः अथवा औकारः, क्षन्तव्य नाम प्रकृते लब्धः वर्तते यः ओकारः, सः ओकारः धातोस्तु नास्ति एव खलु। सः ओकारस्तु प्रातिपदिकस्य अस्ति। कथं? यत् बभ्रु इति प्रातिपदिकं स्वीकृतम् अस्माभिः। तर्हि विपरीतनियमः प्रसूतः स्यात् एवकाराभावे, नाम केवलस्य धातोः एव तत्र एचः गुणः, एचः वान्तादेशः स्यात्। प्रकृते तु धातोः नास्ति, अतः धातोः यदि नास्ति तर्हि अत्रापि वान्तादेशः न स्यात्, अव इति आदेशः न स्यात्। तर्हि प्रकृते अपि अवादेशाभावे एवं खलु तत्र बाभ्रव्यः इति रूपमेव न स्यात् कदापि। बाभ्रोयः इति अनिष्टः प्रयोगः स्यात्, अपेक्षितस्तु बाभ्रव्यः। अतः अत्रापि भवतु, अत्रापि नाम प्रातिपदिकभूतस्यापि तत्र तन्निमित्तस्य एचः वान्तादेशः यथा स्यात् तदर्थं सूत्रे एवकारः क्रियते। समीचीनम्। अतः एवकारः सूत्रकारेण अतीव विचिन्त्य कृतः वर्तते। यद्यपि सत्यं जानीमः यत् धातोस्तन्निमित्तस्य एतावता एव नियमः लब्धः भवति, परन्तु यदा धातोः तन्निमित्तस्य इत्येषः नियमः यदि लभ्यते तर्हि सिद्धे सति आरभ्यमाणः कदाचित् विपरीतनियममपि प्रापयेत्। विपरीतनियमश्च धातोरेव भवेत्, प्रातिपदिकस्य न स्यात्, तन्निमित्तस्य। अतः विपरीतनियमवारणाय तत्र अतिरिक्तं वचनम् एव इत्युक्तं। तेन तत्र सिद्धे सति आरभ्यमाणः विधिः एषः नियमाय इतोपि दार्ढ्याय नियमाय भवति। कस्मै नियमाय भवति? एवकारग्रहणेन, नाम प्रकृते धातोः एव तन्निमित्तस्य एचः वान्तादेशः न, परन्तु प्रातिपदिकस्यापि तन्निमित्तस्य एचः वान्तादेशः भवति इति। समीचीनम्। तदेव अग्रे उक्तवान्। किं? तदेव ओर्गुणः इति उकारस्य गुणः ओकारः कथयति तस्य यादिप्रत्ययनिमित्तकस्य धात्ववयवत्वाभावात्, नाम धातोः अवयवत्वं तस्य नास्ति इति कृत्वा तस्मात् वान्तादेशो न स्यात्, नाम वकारान्तादेशः नैव स्यात्। अतः इष्टनियमावधारणार्थं तन्निमित्तस्य एव इति एवकारः, नाम तन्निमित्तस्य एव इत्यत्र एवकारः पठितः। कुतः? इष्टनियमावधारणार्थम्। इष्टश्च नियमः कः वर्तते? यकारादिप्रत्ययनिमित्तीकृत्य यः एच् धातोः वर्तते तस्यापि अवादेशः भवतु। समीचीनं। यकारादिप्रत्ययं परतः निमित्तीकृत्य, नाम यकारादिप्रत्ययं निमित्तीकृत्य प्रातिपदिकस्य चेत् एच् उत्पन्नः वर्तते तस्यापि अवादेशः भवतु इति एतदर्थं तत्र एवकारः, तत्र एव इति योजितः, एव इति शब्दः अथवा एव इति अव्ययं पृथक्तया अतिरिक्ततया सूत्रे योजितं तत्र ग्रन्थकारेण इत्यर्थः। इति कश्चन विशिष्टः शास्त्रीयः सैद्धान्तिकश्च विचारः अत्र वर्तते। स च विचारः अस्माभिः सम्यक्तया बुद्धौ स्थापनीयः, येन अस्माकं पूर्णतया स्पष्टता स्यात्। धातोस्तन्निमित्तस्य इति सूत्रे पठितानां येषां सिद्धान्तानाम् अधिकाः सिद्धान्ताः न सन्ति,
केवलमिदमेव द्रष्टव्यं धातोः ओकारश्चेत् तं परतः विद्यमानं यकारादिप्रत्ययं निमित्तीकृत्य अस्ति वा न वा तावदेव अवादेशः कर्तव्यः। यत्र तन्निमित्तीकृत्य नोत्पन्नः तत्र अवादेशः न भवति, यथा औयत इति समीचीनम्, अथवा ओयते इति। एवं खलु। अपि च तादृशं यकारादिप्रत्ययनिमित्तीकृत्य यत्र प्रातिपदिकस्यापि उकारस्य गुणः ओ इति सम्पन्नः वर्तते अथवा वृद्धिः औ इति सम्पन्ना वर्तते, तर्हि तस्यापि वान्तादेशः अत्र अस्माभिः निश्चयेन अवगन्तव्यः। बाभ्रव्यः इत्यादीनि रूपाणि साधनीयानि, तानि च अग्रे निश्चयेन पुनः पुनः आगमिष्यन्ति, अग्रे साधयिष्यन्ते अग्रिमेषु प्रकरणेषु। समीचीनम् इति एतावान् विशेषः एतत् सूत्रगतः। अधुना वयं तत्र अग्रिमं सूत्रं प्रविशामः। तत्र अग्रिमं च सूत्रं भवति एवं क्षय्यजय्यौ शक्यार्थे इति। सूत्रे प्रथमं पदं भवति क्षय्यजय्यौ इति, द्वितीयं पदं भवति शक्यार्थे शक्यार्थे इत्येव। तत्र क्षय्यजय्यौ इति प्रथमाविभक्तेः द्विवचनान्तं पदं भवति। शक्यार्थे इति सप्तमीविभक्तेः एकवचनान्तं भवति। तत्र क्षय्यजय्यौ इत्यत्र इतरेतरयोगद्वन्द्वः वर्तते, क्षय्यश्च जय्यश्च। क्षय्यजय्यौ इति ततः शक्यश्चासौ अर्थश्च शक्यार्थः तस्मिन् शक्यार्थे इति सामान्येन एवमपि विग्रहः अत्र कर्तुं शक्यते। विशेषः यदि स्यात् कश्चन स तु व्याख्यायां वक्ष्यत एव। धातोस्तन्निमित्तस्य एव इत्यतः धातोः इति अनुवर्तते, वान्तो यि प्रत्यये इत्यतः यि प्रत्यये इति अनुवर्तते। समीचीनम्। संहितायाम् इत्यधिकारः वर्तते एव। अस्तु, अधुना व्याख्यानम् उपसरामः। किं कथयति? शक्यार्थे क्षय्यजय्यशब्दौ वाचकतया वर्तेते इत्यर्थः। नाम वाच्यः कः? शक्यार्थः। एवं किल? तस्य वाच्यः कः? शक्यार्थः। तस्य वाच्यस्य शक्यार्थस्य वाचकशब्दौ कौ इति क्षय्यं जय्यञ्च। समीचीनम्। अतः क्षय्यजय्यशब्दौ वाचकतया वर्तेते कस्मिन्? शक्यार्थे गम्यमाने इति अर्थः वर्तते। कस्य? सूत्रस्य। शक्यश्चासौ अर्थश्च इति अस्माभिः पूर्वं श्रुतमेव। भवतु नाम अग्रे उच्यते ननु किमपि कार्यं विधेयमत्र न दृश्यते इत्यतः नाम सूत्रे विधेयं कार्यं तु किमपि न दृश्यते। यथा इको एणचि कथयति, इकः स्थाने एण स्यात्, तर्हि एण तत्र विधेयो भवति। एवं खलु? आतुगुणः इति वदति, अवर्णात् पूर्वपरयोः तत्र गुण एकादेशः स्यात्, तादृशं विधेयं तु अत्र किमपि न दृश्यमानं वर्तते। अत्र सूत्रे क्षय्यजय्यौ शक्यार्थे, शक्यार्थे क्षय्यजय्यौ इति, क्षय्यजय्यौ भवतः इत्येव श्रूयते, परन्तु कार्यं किं? विधेयं तु किमपि न दृश्यते खलु। यस्य विधानं क्रियते तद्विधेयं खलु। यदा इको एणचि इत्यत्र यणो विधानं एवं यणो विधानं क्रियते, अतः यण तत्र विधेयं, विधेयः यण। तद्वत् अत्रापि अत्र कश्चन विधेयः एव न दृश्यते खलु, वा न वा? अतः इत्यतः अतः कथयति, किं कथयति तत् पश्यन्तु। यान्तादेशनिपातनार्थमिदम् इति। यान्ते इति व्याख्याता कथयति
प्रातिस्विकविधिं विना प्रातिस्विकम् इत्यस्य अर्थः भवति असाधारणम् इति। असाधारणं विधिं विना, असाधारणविधिः नाम तदेव साधारणापेक्षया यः विधिः किञ्चित् भिन्नः विधिः भवति सः असाधारणः विधिः वर्तते। यथा इको एणचि इत्यनेन एण क्रियते, वृद्धिरेचि इत्यनेन वृद्धिः क्रियते। अतः एणविधेः कृते वृद्धिः इति किञ्चित् असाधारणत्वं भजते, किञ्चित् पार्थक्यं भजते। अतः तादृशः नाम अत्र सामान्येन सरलतया अवगन्तव्यं यदि तर्हि इदम् अवगच्छन्तु। नाम कश्चन विशेषेण अत्र विधिः न कृतः, सः नाम असाधारणः विधिः अत्र कोऽपि न कृतः, तद् विवक्षितम् अत्र एतेन पदेन। केन? प्रातिस्विकविधिः इति पदेन। यथा इको एणचि इत्यत्र एणादेशः, अकस्सवर्णे दीर्घः इत्यत्र सवर्णदीर्घः एकादेशः इत्याद्येवम्। अतः किं कथयति? प्रातिस्विकविधिं विना सिद्धप्रक्रियस्य शब्दस्वरूपस्य निर्देशः निपातनम् इति। निपातनं नाम किं तदुच्यते। प्रातिस्विकविधिं विना नाम असाधारणं विधिं विना सिद्धप्रक्रियस्य शब्दस्वरूपस्य नाम तादृशं शब्दस्वरूपं यस्य प्रक्रिया सिद्धा वर्तते, यस्य प्रक्रियां वक्तुं पृथक्तया सूत्राणि अथवा व्युत्पादनक्रमः नोक्तः इत्यर्थः। तादृशस्य शब्दस्वरूपस्य निर्देशः सूत्रमाध्यमेन यः क्रियते सः निपातनम् इत्युच्यते। इदञ्च अस्माभिः तत्र गौर्यूतौ छन्दस्य उपसङ्ख्यानम् अध्वपरिमाणे च इत्यस्य व्याख्यायां तत्र मूले उक्तम् ऊति यूति इत्यादिना यूतिशब्दो निपातितः तत्रापि पठितं। किं? सिद्धप्रक्रियस्य निर्देशः निपातनम् इति। सिद्धप्रक्रियस्य निर्देशः यः भवति सः निपातनम् इत्युच्यते इत्यर्थः। समीचीनम्। अतः निपातनं किं भवति तदुक्तम्। अग्रे निपातनमिति बहुधा प्रयोक्ष्यते, अतः स्मर्तव्यम्। एषा पङ्क्तिः स्मर्तव्या। किं? प्रातिस्विकविधिं विना अर्थात् असाधारणं विधिं विना। अस्य च अर्थः मया उक्तः एव, नाम पृथक्तया यस्य सूत्रादिमाध्यमेन प्रकृतिप्रत्ययविभागपूर्वकं सूत्रमाध्यमेन यस्य व्युत्पादनं न कृतं, नाम एवं रीत्या असाधारणविधिः कश्चन अन्यः नोक्तः यस्य शब्दस्य साधनाय, तादृशविधिं विना सिद्धप्रक्रियस्य शब्दस्वरूपस्य निर्देशः निपातनं भवति इत्यर्थः। समीचीनम्। अग्रे कथयति तच्च शक्यार्थके यादौ प्रत्यये परे। शक्यार्थे यः कश्चन यकारादिप्रत्ययः भवति विहितः, तादृशशक्यार्थे विहिते यकारादौ प्रत्यये परे क्षिक्षये जिजये इति धातोः एचः अय इति यान्तादेशः स्यात् इति विधानमत्र फलति इति। नाम क्षि इति धातोः शक्यार्थे कश्चन प्रत्ययः यदि क्रियते यकारादिः ततः परतः तस्य धातोः यः गुणः सम्पन्नः भवति, एवं खलु, तस्य गुणत्वेन यः ए इति लब्धः भवति। नाम क्षि इत्यत्र इकारः यः वर्तते तस्य स्थाने ए, जि इत्यत्र इकारः यः वर्तते तस्य स्थाने अपि ए इति गुणद्वारा यः लभ्यते, प्रक्रिया अग्रे वक्ष्यते। यथा क्षय्यं जय्यम् इत्यत्र मूलधातुः कः भवति? क्षय्यम् इत्यत्र क्षिक्षये, जय्यम् इत्यत्र जि जये। तेभ्यः प्रत्ययः विधीयते, यकारादिः प्रत्ययः विधीयते, स च शक्यार्थे विधीयते। केन विधीयते तत्सर्वं वक्ष्यते, अचिरेणैव वक्ष्यते। पङ्क्तेः अर्थं पश्यन्तु, अस्याः तत्र चिन्तनं कुर्वन्तु। क्षिक्षये जीजये इति धातोः एचः अय इति यान्तादेशः, नाम धातोः एच् कथं लभ्यते? तदेव क्षि इत्यस्य इकारस्य ए, जि इत्यस्य चापि इकारस्य ए इति यद् विधानं, तस्य एचः अयादेशः यान्तादेशः स्यात् इति विधानमत्र फलति। नाम एतद्विधानमत्र वस्तुतः विवक्षितं वर्तते एतस्मिन् सूत्रे। यतः अनयोः धात्वोः यः एच् लभ्यते गुणविधानात् परं, तस्य स्थाने अयादेशः वस्तुतः इतः पूर्वं
पठितैः सूत्रैः न प्राप्यमाणः वर्तते, अतः तस्य अयादेशस्य अत्र निपातनं क्रियते इति आहत्य तत्कार्यमत्र ज्ञातव्यम् अस्ति अस्माभिः। अतः अय इति यान्तादेशः, नाम अय इत्याख्यः यान्तादेशः स्यात् क्षि जि अनयोः एचः स्थाने। तद्विधानार्थम् अत्र निपातनमेव साक्षात् कृतम्। नाम सिद्धयोः एव शब्दयोः अत्र साक्षात् पाठः कृतः इत्यर्थः। समीचीनम्। अग्रे कथयति, शक्यार्थे क्षिज्योर्यान्तः इति, क्षिज्योः नाम क्षिश्च जिश्च क्षिजी तयोः क्षिज्योः नाम प्रकृतिवदनुकरणं विधाय धातोः निर्देशः अत्र विवक्षितः तावदेव, नाम क्षीति धातोः जीति धातोश्च इत्यर्थः। शक्यार्थे नाम शक्यार्थे गम्यमाने क्षिज्योः यान्ते इति, शक्यार्थे तत्र क्षीधातुः अस्ति, जी इति धातुः च यः वर्तते तस्य यकारान्तादेशे कर्तव्ये इति, नाम क्षिज्योः यान्ते इति, नाम तत्र क्षिज्योः शक्यार्थे क्षिज्योर्यान्ते इति एतादृशे वचने कर्तव्ये। कथयति अग्रे, प्रातिस्विकविधौ गौरवात् एवं निपातनमिति भावः। एवं खलु नाम तत्र शक्यार्थे गम्यमाने क्षि इति धातोः जि इति धातोः यान्तादेशः भवति, तत्र यकारादिप्रत्यये परतः इति एतावन्तम् अभिप्रायं वक्तुं सूत्रद्वयस्य अथवा त्रयस्य करणापेक्षया अथवा दीर्घस्य सूत्रस्य करणापेक्षया केवलयोः अनयोः एव प्रयोगयोः सिद्ध्यर्थं सूत्रद्वयस्य करणापेक्षया प्रकृते कथयति, नाम प्रातिस्विकविधौ गौरवाद् एवं निपातनमेव निपातनमिति भावः इति, नाम प्रातिस्विकविधौ नाम असाधारणविध्यन्तरस्य आरम्भापेक्षात्, नाम एतस्य प्रयोगस्य सिद्ध्यर्थं कस्यचित् अन्यस्य केषाञ्चन अन्येषां सूत्राणाम् आरम्भापेक्षया साक्षात् गौरवं भवति। नाम तत्र सूत्रं कुर्मः, पृथक् पृथक् अनयोः द्वयोः अपि उदाहरणयोः सिद्ध्यर्थं पृथक् पृथक् सूत्रद्वयं कुर्मः, तत्र वान्तादेशव्यवस्थाञ्च कथयामः इत्यादि कथनापेक्षया तु प्रकृते साक्षात् सिद्धौ शब्दौ एव पठनीयौ, तत्रैव लाघवं वर्तते, किमर्थं गौरवं कर्तव्यम् इति भावः। एषा तत्र निपातनस्य विवक्षा वर्तते। यद्यपि पाणिनिः पश्यन्तु क्षीधातोः एकारः विधीयते, ततः परं यकारादिः प्रत्ययः परतः यदि भवति, तत्र एतावता अस्माभिः पूर्वं यान्तादेशविधीयः पठितः एचो यवायावः इत्यनेन, तेन तत्र यकारान्तादेशः तदेव यकारान्तादेशः ऐ इति क्षे जे इत्यवस्थायाम् एकारस्य भवितुमेव नार्हति। कुतः? अजादिप्रत्ययपरकत्वमपेक्षितम् इति उक्तं। केन उक्तम्? एचो यवायावः इत्यनेन उक्तम्। अतः पुनः एतत् प्रयोगद्वयाय पुनः सूत्रद्वयाकरणापेक्षया न तदेव प्रातिस्विकविधौ प्रातिस्विकविधेः आरम्भापेक्षया नाम पुनः सूत्रद्वयस्य करणापेक्षया तत्र गौरवं भवति। अतः किमर्थम् एतद् गौरवं कर्तव्यं? शब्दद्वयमेव खलु अपेक्षितम्, अनयोः साधुत्वमेव खलु अपेक्षितम्, अतः साक्षात् निपातनमेव कुर्मः इति। सिद्धप्रक्रियस्य शब्दस्वरूपस्य निर्देशः निपातनम् इति च अस्माभिः तत्र ज्ञातमेव श्रुतमेव। अतः अस्य सूत्रस्य तत्र अपेक्षा वर्तते इत्यर्थः। समीचीनम्। इतोपि क्षय्यं जय्यम् इति प्रयोगद्वयस्य विषये विशेषः कश्चन अस्माभिः द्रष्टव्यः वर्तते। स च विशेषः अग्रिमे पाठे विचारयिष्यते। सद्यस्तु एतावन्तं विषयम् उक्त्वा अत्रैव वयं विरमामः। अत्रैव च अद्यतनपाठस्य तत्र उपसंहरणं कुर्मः। क्षय्यमित्यादीनि रूपाणि श्वः अग्रिमे पाठे विचारयिष्यन्ते अथवा अग्रिमे पाठे विचारयिष्यन्ते। मङ्गलं। मुनित्रयं नमस्कृत्य तुक्तिः परिभाव्य च
वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च संज्ञा क्षन्तव्यः अच्सन्धिप्रकरणस्यास्य तत्र षड्विंशः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।